पूर्वं विजयनगरसाम्राज्यकाले कृष्णदेवरायः इति एकः राजा आसीत्। तस्य मन्त्री त्र्यम्बकः इति सेनाधिपः मन्त्री। सः तदानीन्तने काले इमं ग्रामम् आगत्य ग्रामं दृष्ट्वा राजा इच्छति दातुं दानम् उपायनं दातुम् इति सः मन्त्रिमुखेन स्वयमेव दत्तवान्, शासनं कृतवान्। अयं ग्रामः संस्कृतग्रामः, वैदिकग्रामः, यज्ञग्रामः भवतु इति। तदानीं काले, इदानीं तथा नास्ति। एकदन्तवाहिनी इदानीं संस्कृतशिक्षणं चालयति। सर्वे भवन्तः प्रत्यहम् एकदन्तवाहिनीं संस्कृतशिक्षणाय पश्यन्तु, शृण्वन्तु, संस्कृतसम्भाषणम् अभ्यस्यन्तु।